अथ 12ोऽध्यायः। शौनक उवाच शौनक उवाच शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशीर्ष्णोरुतेजसा उत्तराया हतो गर्भ ईशेनाजीवितः पुनः तस्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रेत्य गतवान्यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि नः श्रद्दधानानां यस्य ज्ञानम् अदाच्छुकः सूत उवाच अपीपलद्धर्मराजः पितृवद् रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदः क्रतवो लोका महिषी भ्रातरो मही जम्बूद्वीपाधिपत्यम् च यशश्च त्रिदिवम् गतम् किं ते कामासुरस्पार्हा मुकुन्दमनसोद्विजाः अधिजह्रुर्मुदम् राज्ञः क्षुधितस्य यथेतरे मातुर्गर्भगतो वीरः सतदा भृगुनन्दन ददर्श पुरुषं कञ्चित् दह्यमानोऽस्त्रतेजसाम् अङ्गुष्टमात्रममलम् स्फुरत्पुरटमौलिनम् अपीच्य दर्शनं श्यामम् तडेद्वाससम्मच्युतम् श्रीमद्दीर्घचतुर्बाहुम् तप्तकाञ्चनकुण्डलम् क्षतजाक्षम्
क्षतजाक्षं गदापाणिं क्षतजाक्षं गदापाणिं आत्मनः सर्वतो दिशम् आत्मनः सर्वतो दिशम् आत्मनः सर्वतो दिशम् परिभ्रमन्तमुल्काभां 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 भ्रामयन्तं गदां मुहुः भ्रामयन्तं गदां मुहुः भ्रामयन्तं गदां मुहुः अस्त्रतेजस्वगदयाम् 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 निहारमिव गोपतिः निहारमिव गोपतिः निहारमिव गोपतिः विधमन्तं सन्निकर्षे विधमन्तं सन्निकर्षे विधमन्तं सन्निकर्षे पर्यैक्षतक इत्यसौ पर्यैक्षतक इत्यसौ पर्यैक्षतक इत्यसौ विधूय तदमेयात्मां विधूय तदमेयात्मां विधूय तदमेयात्मां भगवान् धर्मगुग्विभुः भगवान् धर्मगुग्विभुः भगवान् धर्मगुग्विभुः मिषतो दशमासस्य मिषतो दशमासस्य मिषतो दशमासस्य तत्रैवान्तर्धदे हरिः तत्रैवान्तर्धदे हरिः तत्रैवान्तर्धदे हरिः ततः सर्वगुणोदर्के ततः सर्वगुणोदर्के ततः सर्वगुणोदर्के सानुकूलग्रहोदये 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 जज्ञे वंशधरः पाण्डोः जज्ञे वंशधरः पाण्डोः जज्ञे वंशधरः पाण्डोः भूयः पाण्डुरिवौजसाम् भूयः पाण्डुरिवौजसाम् भूयः पाण्डुरिवौजसाम् तस्य प्रीतमना राजाम् तस्य प्रीतमना राजाम् तस्य प्रीतमना राजाम् विप्रैर्धौम्यकृपादिभिः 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 जातकं कारयामास जातकं कारयामास जातकं कारयामास वाचयित्वा च मङ्गलम् वाचयित्वा च मङ्गलम् वाचयित्वा च मङ्गलम् हिरण्यं गां महीं ग्रामान् हिरण्यं गां महीं ग्रामान् हिरण्यं गां महीं ग्रामान् हस्त्यश्वान् नृपतिर्वरान् हस्त्यश्वान् नृपतिर्वरान् हस्त्यश्वान् नृपतिर्वरान् प्रादात् स्वन्नं च विप्रेभ्यः प्रादात् स्वन्नं च विप्रेभ्यः प्रादात् स्वन्नं च विप्रेभ्यः प्रजातीर्थे स तीर्थवित् प्रजातीर्थे स तीर्थवित् प्रजातीर्थे स तीर्थवित् तमूजुर्ब्राह्मणास्तुष्टा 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 राजानं प्रश्रयान्वितम् राजानं प्रश्रयान्वितम् राजानं प्रश्रयान्वितम् एष ह्यस्मिन् प्रजातन्तौ एष ह्यस्मिन् प्रजातन्तौ एष ह्यस्मिन् प्रजातन्तौ पुरूणां पौरवर्षभां पुरूणां पौरवर्षभां पुरूणां पौरवर्षभां दैवेन प्रतिघातेन दैवेन प्रतिघातेन दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषि शुक्ले संस्थामुपेयुषि शुक्ले संस्थामुपेयुषि रातो वोऽनुग्रहार्थाय रातो वोऽनुग्रहार्थाय रातो वोऽनुग्रहार्थाय विष्णुना प्रभ विष्णुना विष्णुना प्रभ विष्णुना विष्णुना प्रभ विष्णुना तस्मान्नाम्ना विष्णुरात तस्मान्नाम्ना विष्णुरात तस्मान्नाम्ना विष्णुरात इति लोके बृहच्छ्रवाः इति लोके बृहच्छ्रवाः इति लोके बृहच्छ्रवाः भविष्यति न सन्देहो भविष्यति न सन्देहो भविष्यति न सन्देहो महाभागवतो महान् महाभागवतो महान् महाभागवतो महान् युधिष्ठिर उवाच युधिष्ठिर उवाच युधिष्ठिर उवाच अप्येष वंश्यान् राजर्षीन्
अप्येष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तिता स्विद्यशसा साधुवादेन सत्तमाः ब्राह्मणावूचुः पार्थप्रजापिता साक्षात् इक्ष्वाकुरिव मानवः ब्रह्मण्यः सत्यसन्धश्च रामो दाशरथिर्यताम् एष दाता शरण्यश्च यता ह्यौषी नरशिभिः यशो वितनिता स्वानाम् दौष्यन्तिरिव यज्वनाम् धन्विनाम् अग्रणीरेश तुल्यश्चार्जुनयोर्द्वयोः हुताश इव दुर्धर्षः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासौ सहिष्णुः पितराविव पितामह समस्साम्ये प्रसादे गिरिशोपमः आश्रयः सर्वभूतानाम् यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्तिदेवैवोदारो ययातिरिव धार्मिकः धृत्या बलिसमः कृष्णे प्रह्लाद इव सद्ग्रहः आहर्तैषोऽश्वमेधानाम् वृद्धानाम् पर्युपासकः राजर्षीणाम् जनयिता शास्ताचोत्पतगामिनाम् निग्रहीता कलेरेश भुवो धर्मस्य कारणात् तक्षकाद् आत्मनो मृत्युम् द्विजपुत्रोपसर्जितात् प्रपत्स्यत
प्रपत्स्यत उपश्रुत्य मुक्तसङ्गः पदं हरेः मुक्तसङ्गः पदं हरेः जिज्ञासितात्मयाथात्म्यो मुनेर्व्याससुदादसौ हित्वेदं नृपगङ्गायां यास्यति अद्धा कुतो भयम् इति राज्ञ उपादिश्य विप्राजातककोविदाः लब्धापचितयः सर्वे प्रतिजग्मुस्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत नरेष्विह स राजपुत्रो ववृधे आशुशुक्लैवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरिव सोन्वहम् यक्ष्यमाणोऽश्वमेधेन ज्ञातिद्रोहजिहासया राजालब्धधनो दध्यौ अन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोच्युतचोदिताः दनं प्रहीणमाजह्रुः उदीच्यां दिशि भूरिशः तेन संभृतसंभारो धर्मपुत्रो युधिष्ठिरः वाजिमेधैस्त्रिभिर्भीतो यज्ञैः समयजधरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजैर्नृपम् उवास कतिचिन्मासान् सुहृदां प्रियकाम्यया ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीं ब्रह्मन् सार्जुनो यदुर्वृतः
सार्जुनो यदुर्वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे 12ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।